श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। एकविंशः सर्गः। एकविंशः सर्गः। रावणतृणीकरणम्। रावणतृणीकरणम्। तस्य तद्वचनं श्रुत्वा। तस्य तद्वचनं श्रुत्वा। सीता रौद्रस्य रक्षसः। सीता रौद्रस्य रक्षसः। तस्य तद्वचनं श्रुत्वा। तस्य तद्वचनं श्रुत्वा। सीता रौद्रस्य रक्षसः। सीता रौद्रस्य रक्षसः। आर्ता दीनस्वरादीनम्। आर्ता दीनस्वरादीनम्। प्रत्युवाच शनैर्वचः। प्रत्युवाच शनैर्वचः। आर्ता दीनस्वरादीनम्। आर्ता दीनस्वरादीनम्। प्रत्युवाच शनैर्वचः। प्रत्युवाच शनैर्वचः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः। आर्ता दीनस्वरादीनम् प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता। दुःखार्ता रुदती सीता। वेपमाना तपस्विनी। वेपमाना तपस्विनी। दुःखार्ता रुदती सीता। दुःखार्ता रुदती सीता। वेपमाना तपस्विनी। वेपमाना तपस्विनी। चिन्तयन्ती वरारोहा। चिन्तयन्ती वरारोहा। पतिमेव पतिव्रता। पतिमेव पतिव्रता। चिन्तयन्ती वरारोहा। चिन्तयन्ती वरारोहा। पतिमेव पतिव्रता। पतिमेव पतिव्रता। दुःखार्ता रुदती सीता वेपमाना तपस्विनी। चिन्तयन्ती वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा। तृणमन्तरतः कृत्वा। प्रत्युवाच शुचिस्मिता। प्रत्युवाच शुचिस्मिता। तृणमन्तरतः कृत्वा। तृणमन्तरतः कृत्वा। प्रत्युवाच शुचिस्मिता। प्रत्युवाच शुचिस्मिता। निवर्तय मनोमत्तः। निवर्तय मनोमत्तः। स्वजने क्रियतां मनः। स्वजने क्रियतां मनः। निवर्तय मनोमत्तः। निवर्तय मनोमत्तः। स्वजने क्रियतां मनः। स्वजने क्रियतां मनः। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता। निर्वर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं। न मां प्रार्थयितुं युक्तं। सुसिद्धिमिव पापकृत्। सुसिद्धिमिव पापकृत्। न मां प्रार्थयितुं युक्तं। न मां प्रार्थयितुं युक्तं। सुसिद्धिमिव पापकृत्। सुसिद्धिमिव पापकृत्। अकार्यं न मया कार्यः। अकार्यं न मया कार्यः। एकपत्न्या विगर्हितम्। एकपत्न्या विगर्हितम्। अकार्यं न मया कार्यः। अकार्यं न मया कार्यः। एकपत्न्या विगर्हितम्। एकपत्न्या विगर्हितम्। न मां प्रार्थयितुं युक्तं। सुसिद्धिमिव पापकृत्। अकार्यं न मया कार्यः। एकपत्न्या विगर्हितम्। कुलं सम्प्राप्तया पुण्यम्। कुलं सम्प्राप्तया पुण्यम्। कुले महति जातया। कुले महति जातया। कुलं सम्प्राप्तया पुण्यम्। कुलं सम्प्राप्तया पुण्यम्। कुले महति जातया। कुले महति जातया। एवमुक्त्वा तु वैदेही। एवमुक्त्वा तु वैदेही। वैदेही। रावणं तं यशस्विनी। रावणं तं यशस्विनी। एवमुक्त्वा तु वैदेही। एवमुक्त्वा तु वैदेही। रावणं तं यशस्विनी। रावणं तं यशस्विनी। कुलं सम्प्राप्तया पुण्यं कुले महति जातया। एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी। राक्षसं पृष्ठतः कृत्वा। राक्षसं पृष्ठतः कृत्वा। भूयो वचनमब्रवीत्। भूयो वचनमब्रवीत्। राक्षसं पृष्ठतः कृत्वा। राक्षसं पृष्ठतः कृत्वा। भूयो वचनमब्रवीत्। भूयो वचनमब्रवीत्। नाहमौपयिकी भार्या। नाहमौपैकी भार्या। परभार्या सती तव। परभार्या सती तव। नाहमौपयिकी भार्या। नाहमौपैकी भार्या। परभार्या सती तव। परभार्या सती तव। राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमौपैकी भार्या परभार्या सती तव। साधु धर्ममवेक्षस्व। साधु धर्ममवेक्षस्व। साधु साधु व्रतं चर। साधु साधु व्रतं चर। साधु धर्ममवेक्षस्व। साधु धर्ममवेक्षस्व। साधु साधु व्रतं चर। साधु साधु व्रतं चर। यथा तव तथान्येषां। यथा तव तथान्येषां। दारा रक्ष्या निशाचर। दारा रक्ष्या निशाचर। यथा तव तथान्येषां। यथा तव तथान्येषां। दारा रक्ष्या निशाचर। धारा रक्ष्या निशाचर। साधु धर्ममवेक्षस्व। साधु साधु व्रतं चर। यथा तव तथान्येषां दारा रक्ष्या निशाचर। आत्मानम् उपमां कृत्वा। आत्मानम् उपमां कृत्वा। स्वेषु दारेषु रम्यताम्। स्वेषु दारेषु रम्यताम्। आत्मानम् उपमां कृत्वा। आत्मानम् उपमां कृत्वा। स्वेषु दारेषु रम्यताम्। स्वेषु दारेषु रम्यताम्। अतुष्टं स्वेषु दारेषु। अतुष्टं स्वेषु दारेषु। चपलं चलितेन्द्रियम्। चपलं चलितेन्द्रियम्। अतुष्टं स्वेषु दारेषु। अतुष्टं स्वेषु दारेषु। चपलं चलितेन्द्रियम्। चपलं चलितेन्द्रियम्। आत्मानम् उपमां कृत्वा स्वेषु दारेषु रम्यताम्। अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियम्। नयन्ति निकृतिप्रज्ञम्। नयन्ति निकृतिप्रज्ञम्। परदारा पराभवम्। परदारा पराभवम्। नयन्ति निकृतिप्रज्ञम्। नयन्ति निकृतिप्रज्ञम्। परदारा पराभवम्। परदारा पराभवम्। इह सन्तो न वासन्ति। इह सन्तो न वासन्ति। सतो वा नानुवर्तसे। सतो वा नानुवर्तसे। इह सन्तो न वासन्ति। इह सन्तो न वासन्ति। सतो वा नानुवर्तसे। सतो वा नानुवर्तसे। नयन्ति निकृतिप्रज्ञम् परदारा पराभवम्। इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते। तथा हि विपरीता ते। बुद्धिराचारवर्जिता। बुद्धिराचारवर्जिता। तथा हि विपरीता ते। तथा हि विपरीता ते। बुद्धिराचारवर्जिता। बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा। वचो मिथ्या प्रणीतात्मा। पथ्यमुक्तं विचक्षणैः। पथ्यमुक्तं विचक्षणैः। वचो मिथ्या प्रणीतात्मा। वचो मिथ्या प्रणीतात्मा। पथ्यमुक्तं विचक्षणैः। पथ्यमुक्तं विचक्षणैः। तथा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणैः। राक्षसानामभावाय। राक्षसानामभावाय। त्वं वा न प्रतिपद्यसे। त्वं वा न प्रतिपद्यसे। राक्षसानामभावाय। राक्षसानामभावाय। त्वं त्वं वा न प्रतिपद्यसे। त्वं वा न प्रतिपद्यसे। अकृतात्मानमासाद्य। अकृतात्मानमासाद्य। राजानमनयेरतम्। राजानमनयेरतम्। अकृतात्मानमासाद्य। अकृतात्मानमासाद्य। राजानमनयेरतम्। राजानमनयेरतम्। राक्षसानामभावाय त्वं वा न प्रतिपद्यसे। अकृतात्मानमासाद्य राजानमनयेरतम्। समृद्धानि विनश्यन्ति। समृद्धानि विनश्यन्ति। राष्ट्राणि नगराणि च। राष्ट्राणि नगराणि च। समृद्धानि विनश्यन्ति। समृद्धानि विनश्यन्ति। राष्ट्राणि नगराणि च। राष्ट्राणि नगराणि च। तथेयं त्वां समासाद्य। तथेयं त्वां समासाद्य। लङ्कारत्नौघसङ्कुला। लङ्कारत्नौघसङ्कुला। तथेयं त्वां समासाद्य। तथेयं त्वां समासाद्य। लङ्कारत्नौघसङ्कुला। लङ्कारत्नौघसङ्कुला। समृद्धानि विनश्यन्ति। राष्ट्राणि नगराणि च। तथेयं त्वां समासाद्य। लङ्कारत्नौघसङ्कुला। अपराधाथवैकस्य। अपराधाथवैकस्य। न चिराद् विनशिष्यति। न चिराद् विनशिष्यति। अपराधाथवैकस्य। अपराधाथवैकस्य। न चिराद् विनशिष्यति। न चिराद् विनशिष्यति। स्वकृतैर्हन्यमानस्य। स्वकृतैर्हन्यमानस्य। रावणा दीर्घदर्शिनः। रावणा दीर्घदर्शिनः। स्वकृतैर्हन्यमानस्य। स्वकृतैर्हन्यमानस्य। रावणा दीर्घदर्शिनः। रावणा दीर्घदर्शिनः। अपराधातवैकस्य न चिराद् विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणा दीर्घदर्शिनः। अभिनन्दन्ति भूतानि। अभिनन्दन्ति भूतानि। विनाशे पापकर्मणः। विनाशे पापकर्मणः। अभिनन्दन्ति भूतानि। अभिनन्दन्ति भूतानि। विनाशे पापकर्मणः। विनाशे पापकर्मणः। एवं त्वां पापकर्माणम्। एवं त्वां पापकर्माणम्। वक्ष्यन्ति निकृता जनाः। वक्ष्यन्ति निकृता जनाः। एवं त्वां पापकर्माणम्। एवं त्वां पापकर्माणम्। वक्ष्यन्ति निकृता जनाः। वक्ष्यन्ति निकृता जनाः। अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। दिष्ट्यैतद्व्यसनं प्राप्तः। दिष्ट्यैतद्व्यसनं प्राप्तः। रौद्र इत्येव हर्षिताः। रौद्र इत्येव हर्षिताः। दिष्ट्यैतद्व्यसनं प्राप्तः। दिष्ट्यैतद्व्यसनं प्राप्तः। रौद्र इत्येव हर्षिताः। रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहम्। शक्या लोभयितुं नाहम्। ऐश्वर्येण धनेन वा। ऐश्वर्येण धनेन वा। शक्या लोभयितुं नाहम्। शक्या लोभयितुं नाहम्। ऐश्वर्येण धनेन वा। ऐश्वर्येण धनेन वा। दिष्टैतद्वसनं प्राप्तः। रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहम्। ऐश्वर्येण धनेन वा। अनन्या राघवेणाहम्। अनन्या राघवेणाहम्। भास्करेण प्रभायथा। भास्करेण प्रभायथा। अनन्या राघवेणाहम्। अनन्या राघवेणाहम्। भास्करेण प्रभायथा। भास्करेण प्रभायथा। उपधाय भुजं तस्य। उपधाय भुजं तस्य। लोकनाथस्य सत्कृतम्। लोकनाथस्य सत्कृतम्। उपधाय भुजं तस्य। उपधाय भुजं तस्य। लोकनाथस्य सत्कृतम्। लोकनाथस्य सत्कृतम्। अनन्या राघवेणाहम्। भास्करेण प्रभायता। उपदाय भुजं तस्य लोकनाथस्य सत्कृतम्। कथं नामोपधास्यामि। कथं नामोपधास्यामि। भुजमन्यस्य कस्यचित्। भुजमन्यस्य कस्यचित्। कथं नामोपधास्यामि। कथं नामोपधास्यामि। भुजमन्यस्य कस्यचित्। भुजमन्यस्य कस्यचित्। अहमौपैकी भार्या। अहमौपैकी भार्या। तस्यैव वसुधापतेः। तस्यैव वसुधापतेः। अहमौपैकी भार्या। अहमौपैकी भार्या। तस्यैव वसुधापतेः। तस्यैव वसुधापतेः। कथं नामोपदास्यामि भुजमन्यस्य कस्यचित्। अहमौपैकी भार्या तस्यैव वसुधापतेः। व्रतस्नातस्य विप्रस्य। व्रतस्नातस्य विप्रस्य। विद्येव विदितात्मनः। विद्येव विदितात्मनः। व्रतस्नातस्य विप्रस्य। व्रतस्नातस्य विप्रस्य। विद्येव विदितात्मनः। विद्येव विदितात्मनः। साधु रावण रामेण। साधु रावण रामेण। मां समानय दुःखिताम्। मां समानय दुःखिताम्। साधु रावण रामेण। साधु रावण रामेण। मां समानय दुःखिताम्। मां समानय दुःखिताम्। व्रतस्नातस्य विप्रस्य विद्येव विदितात्मनः। साधु रावण रामेण मां समानय दुःखिताम्। वने वासितया सार्धम्। वने वासितया सार्धम्। करेण्वेव गजाधिपम्। करेण्वेव गजाधिपम्। वने वासितया सार्धम्। वने वासितया सार्धम्। करेण्वेव गजाधिपम्। करेण्वेव गजाधिपम्। मित्रमौपैकं कर्तुम्। मित्रमौपैकं कर्तुम्। रामस्थानं परीप्सता। रामस्थानं परीप्सता। मित्रमौपैकं कर्तुम्। मित्रमौपैकं कर्तुम्। रामस्थानं परीप्सता। रामस्थानं परीप्सता। वने वासितया सार्धं करेण्वेव गजाधिपम्। मित्रमौपैकं कर्तुम् रामस्थानं परीप्सता। वधं चानिच्छता घोरम्। वधं चानिच्छता घोरम्। त्वयासौ पुरुषर्षभः। त्वयासौ पुरुषर्षभः। वधं चानिच्छता घोरम्। वधं चानिच्छता घोरम्। त्वयासौ पुरुषर्षभः। त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः। विदितः स हि धर्मज्ञः। शरणागतवत्सलः। शरणागतवत्सलः। विदितः स हि धर्मज्ञः। विदितः स हि धर्मज्ञः। शरणागतवत्सलः। शरणागतवत्सलः। वधं चानिच्छता घोरम् त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः शरणागतवत्सलः।